पुरुषः आरोस्येह भवात् पुनः ततो विश्वं जग्रामतो साशनानशने अपि परिपूर्णपदानन्द नमो रामाय वेदसे गृहाणार्घ्यं मया दत्तं कृष्णविष्णो जनार्दन ॐ राम रामाय नमः हस्तयोः अर्घ्यं समर्पयामि अस्माद्विराडिन्यासमनम् अस्माद्विराटजायत विराजो अधिपूरुषः सजातो अख्यरिच्यत अष्टाभो विमधो पुरः नमः सत्याय शुद्धाय नित्याय ज्ञानरूपिणे सुभानाथमनो राम सर्वलोकैकनायक ॐ राम रामाय नमः हे शुद्ध आचमनीयो समर्पयामि ओम तस्मात् विराटजायत विराजो अधिपूरुषः सजातो अख्यरिच्यत अष्टाभो विमधो पुरः यत्पुरुषेण हविषः देवायज्ञमतं वद असन्तो अस्यासीताज्यं ग्रीष्मयधमशरद्धभिः नमः श्रीवासुदेवाय तत्त्वज्ञानस्वरूपिणे अधुपर्चं गृहाणे दण्डानके पतने नमः ॐ राम रामाय नमः मधुपर्कार्धो शुद्धोदको समर्पयामि अथस्तानम् ओम सप्तास्यासन्परिधयः त्रिसप्तसमिधकृताः देवायज्ञं दानाः अभद्रं पुरुषं पुषं ब्रह्माण्डोदरमध्यस्थैः तीर्थैश्च रघुनन्दन नापरिष्याम्यहं हत्या त्वं प्रसीद जनार्दन ॐ राम रामाय नमः शुद्धोदकस्नानो समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि स्वामिवारि कट्टिनటువంటి వస్త్రాలు పెట్టుకో तैयज्ञमिति वस्त्रं तैयज्ञं बलिहि प्रोक्षन्नो पुरुषञ्जातमग्रतः तेन देवा अयजन्त साभ्यादुषतिष्ठते तप्तकाञ्चन सङ्काशं पीताम्बरमिदं हरे सङ्गृहाण जगन्नाथ रामचन्द्र नमोऽस्तुते ॐ राम रामाय नमः वस्त्रयुग्मं समर्पयामि तस्मात् यज्ञादधि यज्ञोपवीतं तत्तैयज्ञं बलिहि तस्मात् यज्ञात् सर्वभूतः सम्मृतं प्रसदाज्यम् अशोकस्ताकृष्टक्रेताजस्यानो आरण्यान् ग्राम्यास्तजे श्रीरामाच्युतदेवेश श्रीधरानन्तराघव ब्रह्मसूत्रं चोत्तरीयं गृहाण रघुनन्दन ॐ राम रामाय नमः यज्ञोपवीतार्थं पुष्पं समर्पयामि तस्मात् यज्ञादिति गन्धं तस्मात् यज्ञात् सर्वभूतः सजसामान्यजज्ञरे चन्ताकोशजज्ञरे तस्मात् यजस्तस्मात् जायत कुङ्कुमाकरुकस्तूरी कर्पूरैर्मिश्रितं जलं तुभ्यं दास्यामि राजेन्द्र श्रीराम स्वीकुरु मे प्रभो ॐ राम रामाय नमः दिव्यपरिमळ चन्दनं समर्पयामि तस्मात् यज्ञात् सर्वभूतः तस्मादश्वा अजायन्त एकेशोभयाततः रामो हजज्ञरे तस्मात् जाता अजामयः किरीटादीनि राजेन्द्र हंसकान्तानि राघव विभूषणानि धृत्वाद्य शोभस्वसामीतयः राम रामाय नमः अलङ्करणार्थं पुष्पाणि समर्पयामि अक्षतान् कुङ्कुमोपेतान् अक्षय्यफलदायक अर्पयेतवपादाब्धे शालीतण्डूलसम्भवान् ॐ राम रामाय नमः अलङ्करणार्थं अक्षतान् समर्पयामि अक्षतैः पूजयामि पुष्पैः पूजयामि अथांग पूजा ओम रामाय नमः आदौ पूजयामि ओम विश्वमूर्तये नमः उल्भो पूजयामि ओम विश्वरूपाय नमः कंठे पूजयामि ओम रघुत्वहाय नमः चामुण्डी पूजयामि ओम रामनान्तकाय नमः ऊरुं पूजयामि ओम लक्ष्मणाग्रजाय नमः कटिं पूजयामि ओम पद्मनाभाय नमः नाभिं पूजयामि ओम दामोदराय नमः उदरं पूजयामि ओम विश्वामित्राय नमः विश्वामित्र प्रियाय नमः वक्षस्थलं पूजयामि ओम सर्वास्त्रधारणे नमः बाहून् पूजयामि ओम परमात्मने नमः भुजं पूजयामि ओम श्रीकण्ठाय नमः कण्ठं पूजयामि ओम वाचस्पतये नमः मुखं पूजयामि ओम राजीवलोचनाय नमः नेत्रो पूजयामि ओम सीतापतये नमः ललाटं पूजयामि ओम ज्ञानगम्याय नमः शिरः पूजयामि ओम सर्वात्मने नमः सर्वाङ्गानि पूजयामि ओम श्रीरामाय नमः ओम रामभद्राय रामचन्द्राय नमः ओम शान्तराय नमः ओम राजीवलोचनाय नमः ओम श्रीमते नमः ओम राजेन्द्राय नमः ओम रघुपुङ्गवाय नमः ओम जानकी वल्लभाय नमः ओम जयेन्द्राय नमः ओम सीतामित्राय नमः ओम जनार्दनाय नमः ओम विश्वामित्रप्रियाय नमः ओम दान्ताय नमः ओम शरणाय नमः
ఓం భావి ప్రమథనాయ నమః ఓం మహాత్మనే నమః ఓం సత్య